संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम शब्द प्रत्यांतों के अभ्यास कर रहे थे, इस पाठ में भी उसी का अनुवर्तन करेंगे। नमो नमः। नमो नमः। स्वागतम सर्वेषां संस्कृत भाषा शिक्षणे। पूर्वतन पाठे भवद्भिः शत्रंत रूपाणां अध्ययनं कृतम्। तत्र च विशेषेण पुल्लिंगे प्रथमैक वचनांतानां रूपाणां परिचयः कारितः अस्ति। संस्कृत वाङ्मये बहुत्र एतादृश शब्दानां प्रयोगः दृश्यते। क्वचित् एकस्मिन्नेव श्लोके बहूनि शत्रंतरूपाणि अपि दृश्यन्ते। यथा भगवद्गीतायां एकः श्लोकः भवति, इदानीं तस्य ध्वनिमुद्रणं श्रावयामि अहम्। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् भगवद्गीतायां पञ्चमे अध्याये एतौ श्लोकौ स्तः। तौ पुनरपि एकवारं पठामि अहम्। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। अत्र बहूनि शत्रन्तरूपाणि प्रयुक्तानि सन्ति, तानि भवन्तः ज्ञातुमर्हन्ति। यथा पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन् धारयन्। भगवद्गीता के इन श्लोकों में कई शत्र प्रत्यांतों का संग्रह है। इदानीं अग्रे वयम् एतेषां रूपाणां बहुवचनरूपं किं भवति, एतेषां पदानां बहुवचनरूपं कथं भवति इत्येतत् जानीमः। गच्छन् इति प्रथमैकवचनान्तं रूपं भवति, तस्य बहुवचनं रूपं गच्छन्तः इति भवति। एवमेव पठन् इत्यस्य बहुवचनं पठन्तः इति भवति, श्वसन् श्वसन्तः इति भवति। गच्छन्तः पठन्तः लिखन्तः आदि बहुवचन रूप हैं, हम आगे इनका अभ्यास देखेंगे। एवं अन्यानि कानिचन पदानि एकवचने अहम् इदानीं वदामि, भवन्तः तस्य बहुवचनरूपं कथयन्तु। गच्छन् गच्छन्तः पठन् पठन्तः पतन् पतन्तः क्रीडन् क्रीडन्तः नयन् नयन्तः पश्यन् पश्यन्तः पृच्छन् पृच्छन्तः मिलन् मिलन्तः त्यजन् त्यजन्तः खादन् खादन्तः जानन् जानन्तः कुर्वन् कुर्वन्तः शृण्वन् शृण्वन्तः उत्
उत्तिष्ठन् उत्तिष्ठन्तः उपविशन् उपविशन्तः स्थापयन् स्थापयन्तः स्मरन् स्मरन्तः स्वीकुर्वन् स्वीकुर्वन्तः आनयन् आनयन्तः रुदन् रुदन्तः गृह्णन् गृह्णन्तः इच्छन् इच्छन्तः। अब तक शत्रु प्रत्यांत पुल्लिंग बहुवचन रूपों का अभ्यास हमने देखा। इदानीं एतेषां रूपाणां वाक्येषु कथं प्रयोगः भवति इति किञ्चित् अभ्यासं कुर्मः। एकवचनस्य रूपाणां वाक्येषु प्रयोगं भवन्तः जानन्ति एव। बहुवचने तदेव वाक्यं कथं परिवर्तनीयम् इति इदानीं पश्यामः। गच्छन् बालकः अथवा बालकः गच्छन् अस्ति, एतत् वाक्यं बहुवचने कथं परिवर्तते? बालकाः गच्छन्तः सन्ति। वृद्धः उपविशन् अस्ति, वृद्धाः उपविशन्तः सन्ति। एवं रूपेण तत्र यस्य पदस्य एतत् शत्रन्तं रूपं विशेषणं भवति तदपि पदं बहुवचने परिवर्तनीयं भवति। यथा बालकः गच्छन् अस्ति इत्युक्ते बालकाः, प्रथमं बालकाः इत्येतत् बहुवचने परिवर्त्य अनन्तरं गच्छन् इति शब्दः अपि परिवर्तनीयः बहुवचने। गच्छन्तः सन्ति, अनन्तरं क्रियापदस्य अपि परिवर्तनम् आवश्यकं भवति। एवं कानिचन वाक्यानि इदानीम् अहं पत्रे प्रदर्शयामि। तेषां बहुवचने परिवर्तनं कुर्वन्तु। नटः अभिनयन् अस्ति, ग्राहकः यच्छन् अस्ति, चोरः धावन् अस्ति, भक्तः नमन् अस्ति, रासभः वहन् अस्ति, शिक्षकः दर्शयन् अस्ति, वादकः वादयन् अस्ति, अर्चकः पूजयन् अस्ति, अर्चकाः पूजयन्तः सन्ति, चालकः चालयन् अस्ति, चालकाः चालयन्तः सन्ति, व्याघ्रः गर्जन् अस्ति, व्याघ्राः गर्जन्तः सन्ति। अत्युत्तमम्। इदानीं ज्ञातवन्तः यथा एकवचनतः कथं बहुवचने शत्रंतरूपाणां परिवर्तनं भवति इति। एक वचन से बहुवचन में परिवर्तन भी आपने देखा। एतानि शत्रंतरूपाणि विशेषणानि भवन्ति, अतः तेषां सर्वासु विभक्तिषु सर्वेषु वचनेषु च रूपाणि भवन्ति। इदानीं भवन्तः एकवचनं रूपं तथा बहुवचनं रूपं केवलं पुल्लिंगे ज्ञातवन्तः। मध्ये द्विवचनम् अपि अस्ति, यथा गच्छन् गच्छन्तौ गच्छन्तः इति भवति, लिखन् लिखन्तौ लिखन्तः इत्युक्ते लिखन् बालकः, लिखन्तौ बालकौ, लिखन्तः बालकाः, गच्छन् पुरुषः, गच्छन्तौ पुरुषौ, गच्छन्तः
पुरुषाः एवमादि रूपाणि भवन्ति। अस्य शत्रंत पदस्य प्रातिपदिकं तकारान्तं भवति। गच्छत् गच्छन् गच्छन्तौ गच्छन्तः इत्येतानि रूपाणि गच्छत् इति तकारान्त पुल्लिंग शब्दस्य भवन्ति। गच्छन् गच्छन्तौ गच्छन्तः एतानि प्रथमा विभक्तौ एकवचन द्विवचन बहुवचन रूपाणि सन्ति। अस्य शब्दस्य प्रातिपदिकं एवं भवति। गच्छत् इति तकारान्तः शब्दः भवति। पुल्लिंगे अस्य शब्दस्य गच्छन् गच्छन्तौ गच्छन्तः इति रूपाणि भवन्ति। एवमेव अन्यानि अपि प्रातिपदिकानि भवन्ति, यथा लिखत् अस्य रूपाणि भवन्तः जानन्ति, लिखन् लिखन्तौ लिखन्तः इत्यादि, पठत् नमत् इत्यादि सर्वं तकारान्तं भवति। इदानीं कानिचन प्रातिपदिकानि अहं वदामि। तेषां एकवचन द्विवचन बहुवचनेषु रूपाणि वक्तव्यानि। जिघ्रत् जिघ्रन् जिघ्रन्तौ जिघ्रन्तः। तिष्ठत् तिष्ठन् तिष्ठन्तौ तिष्ठन्तः। वदत् वदन् वदन्तौ वदन्तः। हसत् हसन् हसन्तौ हसन्तः। धावत् धावन् धावन्तौ धावन्तः। जयत् जयन् जयन्तौ जयन्तः। अपहरत् अपहरन् अपहरन्तौ अपहरन्तः। कुप्यत् कुप्यन् कुप्यन्तौ कुप्यन्तः। शत्रंत पुल्लिंग रूपाणि भवन्तः ज्ञातवन्तः। इदानीं स्त्रीलिंगे शत्रंत रूपाणि कथं भवन्ति इति विचारयामः। गच्छन् इति पुल्लिंग रूपस्य स्त्रीलिंगे गच्छन्ती इति भवति। अहल्या भवती आगत्य स्वनाम फलके लिखतु। अहल्या लिखन्ती अस्ति। अहल्या फलके स्वनाम लिखन्ती अस्ति। अहल्या किं करोति? अहल्या लिखन्ती अस्ति। भवत्याः नाम किम्? मम नाम लिखिता। भवती इदं स्वीकरोतु, खादतु। लिखिता खादन्ती अस्ति। लिखिता किं करोति? लिखिता खादन्ती अस्ति। समीचीनम्। भवती एतत् पुस्तकं पठतु। वाचं देवा उपरि सहना पुस्तकं पठन्ती अस्ति। सहना किं करोति? सहना पुस्तकं पठन्ती अस्ति। समीचीनम्। एवं अन्यानि अपि स्त्रीलिङ्गरूपाणि भवन्ति, यथा गच्छन्ती बालिका शालां गच्छन्ती अस्ति। माता पचन्ती अस्ति। भगिनी चित्रं पश्यन्ती अस्ति। सोदरी पुस्तकं आनयन्ती अस्ति। इदानीं पुल्लिङ्गतः स्त्रीलिङ्गरूपाणि कथं परिवर्तन्ते इति जानीमः। पश्यन्तु, लिखन् एतत् पुल्लिङ्गं रूपम्। अस्य स्त्रीलिङ्गे लिखन्ति इति रूपं भवति। एवमेव गच्छन् गच्छन्ति एतत्
गच्छन् इत्यस्य स्त्रीलिङ्गरूपं भवति। एवम् अन्यानि कानिचन पुल्लिङ्गरूपाणि अहं वदामि, भवन्तः तस्य स्त्रीलिङ्गं रूपं वदन्तु। पश्यन् पश्यन्ति, तिष्ठन् तिष्ठन्ति, जिघ्रन् जिघ्रन्ति, वदन् वदन्ति, स्पृशन् स्पृशन्ति, जपन् जपन्ति, अपहरन् अपहरन्ति, नृत्यन् नृत्यन्ति। एतेषां स्त्रीलिङ्गरूपाणां वाक्येषु प्रयोगः कथं भवति इति इदानीं पश्यामः। अहं वाक्यद्वयं वदामि। माता पचन्ती अस्ति, सहोदरी गच्छन्ती अस्ति। इदानीं भवन्तः एकैकं वाक्यं वदन्तु। भवती आरम्भं करोतु। देविका नृत्यन्ती अस्ति, रमा पाठन पठन्ती अस्ति, लता गीतं गायन्ती अस्ति। उत्तमं, भवती वदतु। भगिनी वस्त्रं प्रक्षालयन्ती अस्ति, बालिका फलं खादन्ती अस्ति, दीपा लिखन्ती अस्ति, रमा दूरदर्शनं पश्यन्ती अस्ति, अम्बा परिवेशयन्ती अस्ति, सीता वनं गच्छन्ती अस्ति, रमा पद्यं गायन्ती अस्ति। समीचीनं, भवती वदतु। पितामही पूजयन्ती अस्ति, भवान् वदतु। गार्गी वेदं पठन्ती अस्ति, सा हसन्ती अस्ति, राधिका लिखन्ती अस्ति। समीचीनम्। इदानीं वाक्येषु स्त्रीलिङ्गशतरन्तरूपाणां प्रयोगः कथं भवति इति भवन्तः ज्ञातवन्तः। एतेषाम् एकवचनरूपाणां बहुवचनरूपम् अपि भवति, यथा गच्छन्ती इत्यस्य गच्छन्त्यः इति बहुवचनं भवति, पठन्ती पठन्त्यः इति बहुवचनं रूपम्, लिखन्ती लिखन्त्यः इति बहुवचने रूपं भवति। भवन्तः ईकारान्तस्त्रीलिङ्गशब्दं जानन्ति किल, नदी गौरी इत्यादि ईकारान्तस्त्रीलिङ्गशब्दान् जानन्ति किल, तद्वदेव एतेषाम् अपि शब्दानां रूपाणि भवन्ति। नदी नद्यः, गौरी गौर्यः, तथा लिखन्ती लिखन्त्यः, गच्छन्ती गच्छन्त्यः, वदन्ती वदन्त्यः, पठन्ती पठन्त्यः, हसन्ती हसन्त्यः। एतेषां द्विवचने रूपाणि नदीशब्दवदेव भवन्ति, यथा लिखन्त्यौ गच्छन्त्यौ पठन्त्यौ भवन्त्यौ इत्यादि। एवम् इदानीं शत्रन्तपदानां पुल्लिङ्गे स्त्रीलिङ्गे च रूपाणि कथं भवन्ति इति ज्ञातवन्तः। लिखन्ति पठन्ति पश्यन्ति आदि स्त्रीलिंग रूप हैं। ईकारांत स्त्रीलिंग शब्द के रूपों के समान इन शब्द के भी रूप होते हैं, जैसे लिखंती लिखंत्यः, गच्छन्ति गच्छन्त्यः। किं चन्द्रमाः प्रत्युपकारलिप्सया करोति गोभिः कुमुदावबोधनम्। किं चन्द्रमाः प्रत्युपकारलिप्सया करोति गोभिः कुमुदावबोधनम्। स्वभाव एवोन्नत चेतसां सतां, स्वभाव एवोन्नत चेतसां सतां,
परोपकार व्यसनं हि जीवितं परोपकार व्यसनं परोपकार व्यसनं हि जीवितं जीवितं किं चंद्रमा प्रत्युपकार लिप्सया करोति गोभिः कुमुदावबोधनं किं चंद्रमा प्रत्युपकार लिप्सया करोति गोभिः कुमुदावबोधनं स्वभाव एवोन्नत चेतसां सतां स्वभाव एवोन्नत चेतसां सतां परोपकार व्यसनं हि जीवितं परोपकार व्यसनं हि जीवितं। चंद्रमाः कुमुदानि स्वकिरणैः विकासयति। सः किं प्रत्युपकारम् अपेक्षते? नैव। एवं लोके सत्पुरुषाः परोपकारव्यसनिनः भवन्ति। परान् उपकृत्य ते किमपि प्रत्युपकारं न निरीक्षन्ते एव। तेषां जीवनं परोपकाराय एव भवति। सुभाषित का अर्थ, चंद्र अपने किरणों से कुमुदों का विकास करता है। वह तो प्रत्युपकार की निरीक्षा के बिना यह काम करता है। ठीक इसी तरह सत्पुरुष प्रत्युपकार की निरीक्षा के बिना दूसरों पर उपकार करते हैं। उनका जीवन परोपकार के लिए ही होता है। दयानंद सरस्वती वर्यः युवावस्थायां विद्याभ्यासार्थं मथुरानगरीं गतवान्। तत्र गुरुः विरजानन्दः स्वपाठशालायाम् अनेकान् ब्रह्मचारिणः व्याकरणादिशास्त्राणि पाठयति। पाठशालायाः अनतिदूरे विरजानन्दस्य उटजे वासः। पाठशालायाः उटजस्य सर्वाणि कार्याणि ब्रह्मचारिणः एव निर्वहन्ति स्म। उटजस्य स्वच्छतायाः दायित्वं दयानन्दस्य आसीत्। कदाचित् सः उटजस्य सम्मार्जनं कृतवान्, कृत्वा अवकरान् राशीकृतवान्, तत्र द्वारस्य समीपे एव त्यक्तवान्। तन्मध्ये कश्चन तम् आहूतवान्, अतः सः अवकरराशिं तत्रैव त्यक्त्वा त्वरया गतवान्। एतस्मिन् अन्तरे गुरुः विरजानन्दः तत्र उटजम् आगतः। सः दृष्ट्या मन्दः आसीत्। उटजं प्रविशन् सः अवकरस्य उपरि पादं स्थापितवान्। तेन सः बहु कुपितः जातः। पृष्टवान् छात्रान् कः अत्र अवकरं क्षिप्तवान् इति। ते उक्तवन्तः दयानन्दस्य इदं कार्यम् इति। तत्क्षणं सः दयानन्दम् आनाय्य दण्डेन तस्य पृष्ठे बहुवारं प्रहृतवान्। कति प्रहाराः गुरुणा दत्ताः इति भगवान् एव जानाति। बहु प्रहारं लब्ध्वा दयानन्दः रोदनम् आरब्धवान्। तस्य रोदनं श्रुत्वा गुरोः मनसि करुणा सञ्जाता। सः पृष्टवान्, मम प्रहारैः महती वेदना जाता वा भवतः इति।
परंतु दयानंदः किम् उक्तवान् जानन्ति वा? सः उक्तवान्, गुरो, मम शरीरं व्यायामाभ्यासेन बहु दृढमस्ति, तत्र प्रहारैः कोऽपि परिणामः न जातः, किन्तु मां प्रहरतः भवतः करे बाधा जाता स्यात् इति अहं खिन्नः अस्मि इति उक्तवान् दयानन्दः। तत् श्रुत्वा विरजानन्दस्य नेत्राभ्याम् अश्रूणि निर्गतानि। सः उक्तवान्, वत्स, भवान् नूनं दयानिधिः एव अस्ति, भगवान् तव मनोरथं पूरयतु। कथायाः अर्थं ज्ञातवन्तः खलु? आम्, ज्ञातवन्तः। धन्यवादः, नमो नमः। नमो नमः। इसी के साथ अब ये पाठ यहीं समाप्त होता है। अगले पाठ में आपसे फिर भेंट होगी, तब तक के लिए धन्यवाद।